गिरिशाय सुनिष्ठाय नमो नेत्राय मदे नमो नेत्राय तवामनाय नमो जगदे नमो वृद्धाय समृद्धये नमो अग्नियाय प्रथमाय आतवे साजिराय नमः श्रीभ्याय नमः पूजाय सामसंज्ञाय नमः श्रोतस्याय सविवेक्याय च नमो ज्येष्ठाय जगनिष्ठाय चतुर्भुजाय चावरजाय च नमो मध्यमाय चावकल्पाय च नमो जगन्याय च पुत्रिकाय च नमः शोभ्याय पुरुषैश्वर्याय च नमो ज्ञान्याय च क्षेम्याय च नमो गुरुवर्याय च कल्याय च नमः श्लोक्याय चावधान्याय च नमो वन्द्याय च कस्याय च भवाय च प्रियेश्वराय च नमः शाश्वताय शाश्वताय च नमः शूराय सावतीर्णे च नमः ब्रह्मणे च वरुणे च बिल्वे च तवजुने च नमः शिवाय च कशेनाय च नमो दुर्योग्याय सागन्याय च नमो दुर्गे च प्रमुचाय च नमो धूयाय च प्रियाय च नमो निषङ्गिने च नमः श्रीणे च सायुधे नमः स्वायुधाय च धन्वने नमः सृज्याय च भक्त्याय च नमः साक्ष्याय च प्रीत्याय च नमः सूर्याय च नमः आद्याय च परिगणिताय च नमः पूज्याय च भक्त्याय च नमो वैश्याय च भक्त्याय च नमः येज्याय च सिद्ध्याय च नमः येज्याय च भक्त्याय च नमो भाग्याय च वेद्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः कान्दाय कारुणाय च नमः छन्दाय पतिपदये च नमः उग्राय च भीमाय च नमो अद्वैताय च गुरुदेवताय च नमो हंसये हरियते च नमो विष्णुभ्यो हरिकेशेभ्यो नमस्काराय च संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवराय च नमः श्रीताय च पूज्याय च नमः पायाय च भार्याय नमः प्रचराय च शरणाय नमः आवायाय च नाट्याय नमः शस्याय च विषेन्द्राय च नमः श्रीरत्याय च प्रभाजाय च नमः गिरिजाय च प्रभत्याय च नमः श्रीजुम्बिलाय च शयनाय च नमः प्रभत्ये च पुनस्त्वये च नमः घोराय च गिर्याय च नमः शल्याय च क्रियेत्याय च नमः काष्ठाय च सर्वश्रेष्ठाय च नमो विजयाय च श्रेयाय च भव्याय च रजस्याय च नमः च हरिद्याय च नमः भोग्याय सौलभ्याय नमः भूर्याय सूर्याय नमः पन्याय पन्नसत्याय च नमो बकुलमहानाय सावित्रे नमः आस्तिगते च प्रस्तिगते च नमो देवानागुप्तये नमो ऋषिनगेभ्यो नमो विचिन्वन्तेभ्यो नमः आत्मनवेभ्यो नमः आदिवत्तेभ्यः जावे अन्धदस्वरे दरिद्रं नीललोहिता येषां पुरुषाणां येषां मधुरां माभेर्मालोभो येषां किञ्चनामते राजेरुद्रशिवाधनो शिवा विश्वावहेयसिनी शिवा रुद्रस्य वेयसी जया जीवते शिवाकुं रुद्राय कवचे कवस्तिने जयतीराय प्रहराय मदिम् यदा नस्तमवश्रीपते चतुष्पदे शम्भुश्चन्द्रामे अस्मन्ननादुरम् विदानो विद्यावनो मयस्सुरिश्चयत्तीराय नमसारि देवते दवरुक्तप्रणीतौ मानो महान्तमुतमानो अद्भुतं मानवुक्तन्तमुतमानवुक्तिदम् मानो वदे विगरन्मो नमः श्रियामानस्तन्नो उद्धरीकरा मानस्तो वेतनये मानहायुषिमानो भोषमानो अस्ते वीरकरा वीरान्मानो रुद्रमानितो वदे अविष्णन्तो नमता विदेवते आरात्ते गोप्तवदपूर्णस्मे तयद्वीराय पुण्यमन्ते
नो अधिदेवो सहस्राणि सहस्राणि